श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीमद्भागवते तृतीयस्कन्धे द्वितीयोऽध्यायः। श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः। श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः। यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैच्छद् रचयन् यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जरसङ्गतः। पृष्टो वार्तां प्रतिब्रूयात् भर्तुः पादावनुस्मरन् स मुहूर्तमभूत् तूष्णीं कृष्णाङ्घ्रिसुधया भृशं तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः। पुलकोद्भिन्न सर्वाङ्गो मुञ्जन्मीलदृशाशुचः पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः। शनकैर्भगवल्लोकात् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहोद्धव उत्स्मयन्। उद्धव उवाच कृष्णद्युमणिनिं लोचे गीर्णेष्वजगरेणः किं नुनः कुशलं ब्रूयां गतश्रीषु गृहेष्वहं दुर्भगो बत लोकोऽयं यदवो नितराम् अपि ये संवसन्तो न विदुः हरिं मीना इवोडुपम् इंगितज्ञाः पुरुप्रौढा एकारामाश्च सात्वताः सात्वतां वृषभं सर्वे भूतावासं ममंसत देवस्य मायया स्पृष्टा ये चान्यदसदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैः आत्मन्युक्तात्मनो हरौ प्रदर्श्यातप्ततपसाम् अवितृप्तदृशां नृणाम् आदायान्तरधाद्यस्तु स्वबिम्बं लोकलोचनं यन्मर्त्यलीलौपैकं स्वयोग मायाबलं दर्शयता गृहीतं विस्मापनं स्वस्य च सौभगर्धेः परं पदं भूषणभूषणाङ्गं यद्धर्मसूनोर्बदराजसूये निरीक्ष्य दृक् स्वस्त्ययनं त्रिलोकः कार्त्स्न्येन चाद्येह गतं विधातुः अर्वाक्सृतौ कौशलमित्यमन्यत यस्यानुरागप्लुतः सरास लीलावलोकप्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्त धियोवतस्तुः किल कृत्यशेषाः स्वशान्तरूपेष्वितरैस्वरूपैः अभ्यर्ध्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो ह्यजोऽपि जातो भगवान् यथा गृही मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभयात् इव स्वयं पुराद्यवात्सीद्यदनन्तवीर्यः दुनोति चेतः स्मरतो ममैतत् यदाह पादावभिवन्त्य पित्रोः ताताम्बकं साधुरुशङ्कितानां प्रसीदतं नो कृतनिष्कृतीनां को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रूविटपेन भूमेः भारं कृतान्देन तिरश्चकार दृष्टा भवद्भिर्ननुराजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यग् योगेन कस्तद्विरहं सहेत तथैव चान्ये नरलोकवीरा य आहवे कृष्णमुखारविन्दं नेत्रैः पिबन्धो नयनाभिरामं पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यातिशयस्त्र्यधीशः स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिश्चिरलोकपालैः किरीटकोट्येडितपादपीठः तत्तस्य कैङ्कर्यमलं भृतान्नो विग्लापयत्यङ्गयदुग्रसेनं तिष्ठन्निषण्णं परमेष्ठिधिष्ण्ये न्यबोधयद्देव निधारयेति
अहोबकीयं स्तनकालकूटं जिगांसया पाययदप्यसाध्वी लेभे गतिं दात्री उचितां ततोऽन्यं कं वा दयालुं शरणं व्रजेम मन्ये सुरान् भागवतां स्त्र्यधीशे संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे चक्षदतार्क्ष्यपुत्रम् अंसे सुनाभायुधमापतन्तम् वसुदेवस्य देवक्यां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याः शमजेनाभियाजितः ततो नन्दव्रजमितः पित्रा कंसाद्बिबिभ्यता एकादश समास्तत्र गूढार्चिर्सबलो वसते परीतो वत्सपैर्वत्सान् चारयन् व्यहरद्विभुः यमुनोपवने कूजत् द्विजसङ्कुलिताङ्घ्रिपे कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां रजौकसां रुदन्निव हसन्मुग्ध बालसिंहावलोकनः स एव गोधनं लक्ष्म्या निकेतं सितगोवृषं चारयन्ननुगान् गोपान् रणद्वेणुररीरमते प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुदत्तांस्तान् बालः क्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्गावः तत्तोऽयं प्रकृतिस्थितम् अयाजयत् गोसवेन गोपराजं द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्व्ययं विभुः वर्षतीन्द्रे व्रजः कोपाद् भग्नमानेति विह्वलः गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता शरत्शशिखरैर्मृष्टं मानयन् रजनीमुखं गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः शरत्शशिखरैर्मृष्टं मानयन् रजनीमुखं गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।